नमो नमः मित्राणि। नमः संस्कृताय। अद्य वयं नवमी कक्षायाः अर्धवार्षिकपरीक्षायाः संस्कृतविषयस्य प्रश्नपत्रं हल कुर्मः। स्वागतं सर्वेषां। पूर्वं निर्देशाः। सर्वे प्रश्नाः अनिवार्याः सन्ति। प्रश्नानां सम्मुखे अङ्काः प्रदत्तः। प्रथमः प्रश्नः। उचितविकल्पं चित्वा लिखत। गुणवान् इत्यस्मिन् पदे प्रत्ययः अस्ति। अत्र कः प्रत्ययः? तु अत्र विकल्पाः सन्ति। मतुप्, क्तवतु, तत्यत्, शानच्। तो अत्र पश्यन्तु, अत्र लिखितमस्ति क। नीलवर्णेन क लिखितमस्ति, अर्थात् गुणवान् अस्मिन् क प्रत्ययः अस्ति। द्वितीयः। पठन् इत्यस्मिन् पदे प्रत्ययः अस्ति। तो अत्र ख लिखितमस्ति, ख। पठन् मध्ये शत्रिप्रत्ययः अस्ति। तृतीयं। वाल टाप् इत्यस्मिन् पदं भविष्यति तु घ। बाल टाप् योजयामः चेत् बाला भविष्यति। दानवीरः, जीमूतवाहनः, राजकुमारः इत्यस्मिन् विशेष्यपदम् अस्ति तु ख अस्ति, जीमूतवाहनः। श्वेतः अश्वः धावति इत्यस्मिन् वाक्ये विशेष्यपदम् अस्ति। ख अश्वः। ग्रामे निर्धनः ब्राह्मणः वसति इत्यस्मिन् वाक्ये विशेषणपदम् अस्ति। ख निर्धनः। अग्रे कुटिलः जनः विश्वसनीयाः न भवन्ति इत्यस्मिन् वाक्ये विशेषणपदम् अस्ति। क कुटिलः। एकपदेन उत्तरं संस्कृतभाषायां लिखत। आयतलोचना का आसीत्? तो उत्तरं भविष्यति सीता। तुला कीदृशी आसीत्? उत्तरं भविष्यति लौहघटिता। कुत्र दरिद्रता न भवेत्? उत्तरं भविष्यति वचने। एकं सुभाषितमस्ति, वचने का दरिद्रता, तत्र लिखितमस्ति वचने। नीरसः इत्यस्य पदस्य विलोमपदं किम् अस्ति? सरसः। सरस्वती इत्यस्य पदस्य पर्यायपदं लिखत। तो वाणी अथवा वाग्देवी। पर्वतः इत्यस्य पदस्य पर्यायपदं लिखत। गिरिः, काननम्, अद्रिः इत्यादि। इतोपि अनेकाः पर्यायशब्दाः भवितुं शक्नुवन्ति। समीपम् इत्यस्य पदस्य विलोमपदं किम् अस्ति? तु दूरम्। अग्रे तृतीयं प्रश्नं पश्यामः। तृतीयः प्रश्नः। कोष्ठकेषु प्रदत्तशब्दैः रिक्तस्थानानि पूरयत। रामात् पदे विभक्ति अस्ति। रामात् पदे का विभक्ति अस्ति? पंचमी। राजन् शब्दस्य तृतीया विभक्तेः शब्दरूपम् अस्ति। किं भविष्यति? राज्ञा। फलं पदे विभक्तिः अस्ति। का विभक्तिः अस्ति फलं मध्ये? प्रथमा विभक्तिः अस्ति। अधिकारः पदे उपसर्गः अस्ति। कः उपसर्गः? अधि उपसर्गः। वि उपसर्गयुक्तं पदम् अस्ति। किमस्ति? विहारो। पश्यन्तु, तत्र लिखितमस्ति कृषकः ग्रामं गच्छति। अस्मिन् वाक्ये संज्ञापदम् अस्ति कृषकः। शुद्धवाक्यानां समक्षम् आम्, अशुद्धवाक्यानां समक्षं न लिखत। पठन्ति इत्यस्मिन् पदे बहुवचनम् अस्ति।
आम् सत्यं। वदामि इत्यस्मिन् पदे प्रथमपुरुषः अस्ति न। अगच्छत् इत्यस्मिन् पदे गम् धातुः अस्ति आम्। श्रुतम् अव्ययपदम् अस्ति न। सर्वत्र अव्ययपदं नास्ति। अत्र किञ्चित् विपर्ययः उल्टा लिखितमस्ति। सर्वत्र अव्ययपदम् अस्ति अत्र भविष्यति आम्। सर्वत्र अव्ययपदं न अस्ति तो अत्र भविष्यति आम्। पुनः षष्ठे पश्यन्तु। त्वं पत्रं लिखसि इत्यस्मिन् वाक्ये त्वं सर्वनामपदमस्ति, सर्वनामपदं नास्ति तो अत्र भविष्यति न। अत्र किञ्चित् परिवर्तनं कुर्वन्तु। जो छठवें में लिखा है वो पाँचवें में आएगा, जो पाँचवें में लिखा है वो छठवें में आएगा। अग्रे पश्यामः। युग्ममेलनं कुरुत। मनः हरः मनोहरः फ लिखितमस्ति। चन्द्रशेखरः बहुब्रीहि द। रमेशः गुणसन्धिः ब। तत्पुरुषसमासः सभापण्डितः स। व्यञ्जनसन्धिः अ। सज्जनः यथाशक्तिः इ। अव्ययीभावः। अग्रे पश्यामः। जटायुः केन वामबाहुं दशति। संस्कृते उत्तरं लिखत। तो जटायुः तुण्डेन वामबाहुं दशति। अत्र ध्यानेन पश्यन्तु। यदि हम यहाँ ध्यान देंगे तो तत्र केवलमेव केन स्थाने तुण्डेन करणीयम्। जिस प्रकार हम एक पद में उत्तर लिखते हैं वैसा ही लिखना है, सिर्फ केन के स्थान पर तुण्डेन कर देंगे तो और बाकी लाइन लिख देंगे तो ये हमारा 2 नंबर का क्वेश्चन सही हो गया। जटायुः केन वामबाहुं दशति तो कहा जटायुः तुण्डेन वामबाहुं दशति। अथवा कविः वाणीं किं कथयति तो कविः वाणीं नवीनां वीणां निनादितुं कथयति। अग्रे सप्तमः प्रश्नः। अन्ते तपोदत्तः विद्याग्रहणाय कुत्र गतः। तो अन्ते तपोदत्तः विद्याग्रहणाय गुरुकुलं गतः उत्तरम् एवं भविष्यति। अथवा मध्ये अस्ति कालः कस्य रसं पिबति तो कालः क्षिप्रम् अक्रियमाणस्य आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः रसं पिबति। अथवा मध्ये अभवत्। अग्रे पश्यामः। अष्टमः प्रश्नः। जीर्णधनः गिरिगुहाद्वारं कया आच्छाद्य गृहम् आगतः। अत्र पश्यन्तु उत्तरं भविष्यति जीर्णधनः गिरिगुहाद्वारं बृहत् शिलया आच्छाद्य गृहम् आगतः। अथवा मध्ये जीमूतवाहनः कल्पतरुम् उपगम्य किम् उवाच किम् उक्तवान्। तो जीमूतः कल्पतरुम् उपगम्य उवाच देव त्वया अस्मत् पूर्वम् अभीष्टकामाः पूरिताः। ममैकं काम पूरय यथा पृथिवीम् अदरिद्रां पश्यामि तथा करोतु। वयं लघुरूपेण एवं लेखितुं शक्नुमः। जीमूतवाहनः कल्पतरुम् उपगम्य किम् उक्तवान् तो वयं लेखितुं शक्नुमः उत्तरं जीमूतवाहनः कल्पतरुम् उपगम्य उक्तवान् पृथिवीं यथा अदरिद्रां पश्यामि तथा करोतु। नवमः प्रश्नः। बालः कदा क्रीडितुम् अगच्छत् तो बालः कदा स्थाने आगमिष्यति पाठशालागमनवेलायां। बालः पाठशालागमनवेलायां क्रीडितुम् अगच्छत्।
अथवा मध्ये पश्यन्तु यत्नेन किं रक्षेत वित्तं वृत्तं वा। यत्नेन वृत्तं रक्षेत, वृत्तम् इत्युक्ते चरित्रं रक्षेत। तपोदत्तः केन प्रकारेण विद्यामवाप्तुं प्रवृत्तो अभवत्। तपोदत्तः तपस्यया विद्यामवाप्तुं प्रवृत्तः अभवत्। अथवा बालिका किं दृष्ट्वा आश्चर्यचकिता जाता। बालिका वृक्षस्योपरि स्वर्णमयं प्रसादं दृष्ट्वा आश्चर्यचकिता जाता। अग्रे पश्यन्तु 11 प्रश्नः। जटायुः रावणं किं कथयति। उत्तरं जटायुः रावणं कथयति यत् हे रावण, परदाराभिमर्शनात् नीचां मतिं निवर्तय। अथवा मल्लिका चन्दनश्च मासपर्यन्तं धेनोः सेवा कथम् अकुरुताम्। अत्र प्रश्नपत्रे सेवा नास्ति। मल्लिका चन्दनश्च मासपर्यन्तं धेनोः सेवा कथम् अकुरुताम्। उत्तरं भविष्यति मल्लिका चन्दनश्च मासपर्यन्तं धेनोः सेवायां निरतौ अभवताम्। मासादिकं गुडादिकञ्च अभोजयताम् इत्यादिकं कार्यं मासपर्यन्तम् अकुरुताम्। 12 प्रश्नः। व्यञ्जनवर्णे कति वर्गाः सन्ति। तो प्रत्येकवर्गे कति वर्णाः भवन्ति। व्यञ्जनवर्णे कति वर्गाः सन्ति। व्यञ्जनवर्णे 5 वर्गाः सन्ति। कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः। पुनः प्रत्येकवर्गे कति वर्णाः सन्ति। तो प्रत्येकवर्गे 5 वर्णाः सन्ति। यथा क, ख, ग, घ, ङ। अथवा स्वरवर्णानां नामानि लिखत। तो स्वरवर्णाः के सन्ति। तो 13 स्वरवर्णाः सन्ति। आ, इ, उ, रि, लृ। आ, इ, उ, रि, लृ, क्षम्यतां, रि, ए, ऐ, ओ, औ। अत्र लिखितानि सन्ति 13 वर्णाः। 13 प्रश्नः। अधोलिखितानि वाक्यानि कः का कम काम प्रति कथयति। कोऽपि द्वे, इनमें से कोई 2 करना है। कौन किसको क्या बोल रहा है। यथा सिकताः जलप्रवाहे स्थास्यन्ति किम्। अत्र कः वदति। तपोदत्तः वदति। कं वदति। तो पुरुषं प्रति। पुरुषं प्रति इत्युक्ते इन्द्रं प्रति। तत्र एकः पाठः आसीत्, तत्र वदति। पाठस्य नाम अस्ति सिकता सेतुः। सिकता सेतु मध्ये बालकस्य पुनः इन्द्रस्य मध्ये द्वयोः मध्ये वार्ता भवति। तो सिकताः जलप्रवाहे स्थास्यन्ति किम्। कौन कह रहा है। तपोदत्तः। कं वदति। पुरुषं इन्द्रं प्रति। तण्डुलान् मा भक्षय। का वदति। बालिका वदति। कं प्रति। स्वर्णकाकं प्रति। धन्यवाद मातुल याम्यधुना। का वदति। उमा वदति। कं प्रति। चन्दनं प्रति। रेखांकित पदान्यधिकृत्य प्रश्ननिर्माणं कुरुत कोऽपि द्वे। अत्र यहाँ जो अंडरलाइन है उसके आधार पर कोई 2 प्रश्न निर्माण करना है। कोऽपि द्वे। चटकः स्वकर्मणि व्यग्रः आसीत्। तो चटकः कस्मिन् व्यग्रः आसीत्। चटकः स्वकर्मणि व्यग्रः आसीत्। तपोदत्तः अक्षरज्ञानं विनैव वैदुष्यमवाप्तुम् अभिलषति। अत्र अंडरलाइन भविष्यति विनैव। अक्षरज्ञानं विनैव मध्ये उभयोः अधः। तो तपोदत्तः कथं वैदुष्यम् अवाप्तुम् अभिलषति। तो तपोदत्तः अक्षरज्ञानं विनैव वैदुष्यम् अभिलषति। सूर्योदयात् पूर्वमेव बालिका तत्रोपस्थिता।
कस्मात् पूर्वमेव बालिका तत्र उपस्थिता प्रश्नं भविष्यति एवं निर्माणम्। अशुद्धकारकवाक्यानां शुद्धिः करणीयः कोऽपि द्वे। अत्र अशुद्धवाक्याः लिखिताः सन्ति, अत्र अशुद्धवाक्यानि लिखितानि सन्ति, तत्र शुद्धिः करणीया। सैनिकः अश्वेन पतति, अशुद्धमस्ति तु अश्वेन स्थाने अश्वात् आगमिष्यति, सैनिकः अश्वात् पतति। छात्राः क्रीडाक्षेत्र क्रीडन्ति, तु अत्र आगमिष्यति छात्राः क्रीडाक्षेत्रे क्रीडन्ति। श्रीरामं नमः, तु नमः योगे चतुर्थी भवति, श्रीरामाय नमः। अधोलिखितं गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। वयं प्रश्नं पश्यामः। श्रेष्ठीपुत्रः किम् आदाय अभ्यागतेन सह प्रस्थितः? तु श्रेष्ठीपुत्रः स्नानोपकरणमादाय अभ्यागतेन सह प्रस्थितः। श्रेष्ठी किं पृष्टवान्? भो अभ्यागत, कथ्यतां कुत्र मे शिशुः इति श्रेष्ठी पृष्टवान्। शिशुं नदीतटात् केन हृतः? तु शिशुं नदीतटात् केन हृतः? शिशुं नदीतटात् श्येनेन, श्येनेन इत्युक्ते बाज्, श्येनेन हृतः। अथवा पश्यन्तु, लोभाविष्टा बालिका कीदृशीं मञ्जूषां नयति? तु लोभाविष्टा बालिका बृहत्तमां मञ्जूषां नयति। गृहमागत्य तया का समुद्घाटिता? गृहमागत्य तया मञ्जूषा समुद्घाटिता। का लोभं पर्यतजत्? तु सा इत्युक्ते बालिका लोभं पर्यतजत्। सप्तदशं पश्यन्तु। सप्तदशः प्रश्नः अत्र लिखितमस्ति। अधोलिखितं पद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। अधः एकः श्लोकः अस्ति। जटायुस्तमतिक्रम्य तुण्डेनास्य खगाधिपः वामबाहून् दश तदा व्यपाहरदरिन्दमः। अरिन्दमः खगाधिपः कति बाहून् व्यपाहरत्? तो अरिन्दमः खगाधिपः 10 वामबाहून् व्यपाहरत्। अत्र पश्यन्तु, अरिन्दमः खगाधिपः कति बाहून् व्यपाहरत्? तो अरिन्दमः खगाधिपः 10 बाहून् व्यपाहरत्। जटायुः केन वामबाहुं दशति? तो जटायुः तुण्डेन वामबाहुं दशति। अरिन्दमः कः आसीत्? तो अरिन्दमः जटायुः आसीत्। अथवा प्रश्नान् पश्यामः। काः स्वयम् अम्भः न पिबन्ति? तो नद्यः स्वयम् अम्भः न पिबन्ति। वृक्षाः स्वयं कानि न खादन्ति? तो वृक्षाः स्वयं फलानि न खादन्ति। केषां विभूतयः परोपकाराय एव भवन्ति? तो सतां विभूतयः परोपकाराय एव भवन्ति। अधोलिखितं नाट्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। पश्यन्तु अत्र उत्तरे। का जलप्रवाहे न स्थास्यन्ति? तो का सिकता जलप्रवाहे न स्थास्यन्ति। पुरुषः काभिः सेतुनिर्माणं कर्तुं प्रयतते? पुरुषः सिकताभिः सेतुनिर्माणं कर्तुं प्रयतते। कः सोपानसहायतया न अधिरोढुं विश्वसति? तो पुरुषः अथवा इन्द्रः सोपानसहायतया न अधिरोढुं विश्वसति। अथवा मध्ये पश्यामः। मासानन्तरम् उमायाः पितामहस्य गृहे किं भविष्यति? तो मासानन्तरम् उमायाः पितामहस्य गृहे महोत्सवः भविष्यति। तत्र कियत् दुग्धम् अपेक्षते? तो तत्र 30 सेटकमिति। तत्र लिखितमस्ति 30 सेटकमिति।
का चंदनम धन्यवाद दत्ता तो उमा चंदनम धन्यवाद दत्ता। अधः पश्यन्तु प्रदत्तशब्दैः रिक्तस्थानानि पूरयत कोऽपि द्वे कोई दो। तस्य उद्याने कल्पतरु आसीत्। कस्य उद्याने आसीत् तो गृहस्थस्य गृहस्य उद्याने कल्पतरु आसीत्। चन्दनः नारी स्वतन्त्रतायाः आसीत्। कः आसीत्? समर्थकः आसीत्। चन्दनः नारी स्वतन्त्रतायाः समर्थकः आसीत्। सर्वत्र यशः प्रथितं तो जीमूतवाहनस्य सर्वत्र यशः प्रथितं। विद्याध्ययनाय गच्छामि तो विद्याध्ययनाय गुरुकुलमेव गच्छामि। अत्र पश्यन्तु विंशः प्रश्नः। प्रश्नपत्रे समागतान् श्लोकान् विहाय स्वपाठ्यपुस्तकस्य सुभाषितद्वयं लिखत। तो छात्राः किमपि सुभाषितद्वयं लेखितुं शक्नुवन्ति। स्वस्य प्राचार्याय कृते अवकाशार्थम् एकं प्रार्थनापत्रं सामान्यमस्ति, भवन्तः लेखितुं शक्नुवन्ति। अधोलिखितम् अपठितगद्यांशं सम्यक् पठित्वा तदाधारितानां प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। कोऽपि चत्वारः। संसारे दुःखानां मूलकारणं किम्? तो संसारे दुःखानां मूलकारणम् अज्ञानम्। समाजे अनेके विकाराः कथं जायन्ते? तो अज्ञानात्। समाजे अनेके विकाराः अज्ञानात् जायन्ते। के उपद्रवाः अस्मान् पीडयन्ति? हिंसा भ्रष्टाचारादयः उपद्रवाः अस्मान् पीडयन्ति। वयं केन अज्ञानस्य अन्धकारं हर्तुं सज्जाः भवेम? तो वयं शिक्षायाः प्रकाशेन अन्धकारं हर्तुं सज्जा भवेम। अस्य गद्यांशस्य शीर्षकं किं लिखत? तो अस्य गद्यांशस्य शीर्षकम् अस्ति अज्ञानं दुःखस्य मूलकारणम्। अग्रे प्रश्नः अस्ति अधोलिखितेषु एकं विषयं स्वीकृत्य शतशब्देषु संस्कृतभाषायां निबन्धं लिखत। निबन्धलेखनीयमस्ति। तो परोपकारः, छात्रजीवनं, पर्यावरणं संस्कृतभाषायाः। अत्र भवन्तः निबन्धं लेखितुं शक्नुवन्ति। एवं प्रकारेण अद्य वयं नवमीकक्षायाः संस्कृतस्य प्रश्नपत्रं हल् कृतवन्तः। श्वः अग्रे पुनः किमपि नूतनम् आगमिष्यति। भवन्तः यदि अस्माभिः सह भवितुमिच्छन्ति चेत् लैक् शेर् सब्स्क्रैब् कुर्वन्तु। धन्यवादः मित्राणि। नमो नमः। नमः संस्कृताय।